श्रीपरमात्मने नमः। विष्णुसहस्रनामस्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेवा अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। त्वमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यश्च यजमानस्त्वमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षां स्तवैर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगच्छये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयाप्यहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधाना पुरुषेश्वरः। नारसिंह वपु श्रीमान् केशवः पुरुषोत्तम सर्वः सर्वशिवस्थाणुर्भूतार्निधिरव्ययः। सम्भवो भावनो भर्ता परभवः प्रभुरीश्वरः स्वयम्भुः शम्भुरादित्यः पुष्कराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः। विश्वकर्मा मनुस्तष्टा स्तविष्ठः स्तविरो ध्रुवः अग्राह्यः श्वासतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रीककुग्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकप्रमेयात्मा सर्वयोगविनिश्रतः। वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षौ वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्द्रष्ट चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्दैश्य वपुः श्रीमान् मेयात्मा महादिधृक्। महेशवासो महीभर्ता श्रीनिवास सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः। मरिचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतभाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारधिः। अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवर्तात्मा संव्रतः सम्प्रमर्दनः। अह संवर्तको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टा सृष्टिकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाही वृषभो विष्णुर्विश्वप्रभा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाङ्मे महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः सुप्रविष्टः प्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्कराद्युतिः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधम् जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनोऽनलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृत् युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित्। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रतितः प्राणः प्राणदो वासुवानुजः। अपामनिधिरधिष्ठानम् प्रमथः प्रतिष्ठितः। स्कन्दः स्कन्दरो धुर्यो वरदो वायुवाहन। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्ताररस्ताढः शूरः शौरिजनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्द्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः शमयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरशः। महीधरो महाभागो वेगवानमिताशनः। उद्भवाक्षोभणो देवः श्रीगर्भः परमेश्वरः। करणम् कारणम् कर्ता विकर्ता गहनो गुह। व्यवसायो व्यवस्थान स्थान स्थानदो ध्रुवः। परिर्धिः परमस्पष्ट तुष्टः पुष्टशुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रह। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्तवस्ताणुः प्रमाणम् बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्वीणास्तिष्ठोर्भूधर्मयुपो महाखगः। नक्षत्रनेमि नक्षत्री क्षमः क्षामः शमीहनः। यज्ञ इज्यो महेयश्च क्रतुः सत्रम् सताम् गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रता सुमुखा सूक्ष्मा सुघोषो सुखदा सुहृत्। मनोहरजितः क्रोधो वीरबाहुर्विदारणः। स्वाप्नः स्ववशो व्यापी नैकात्मा नैककर्मकृत। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुब्धर्मकृद्धर्मी सदसच्छर अक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतभः सोमा पुरुजित् पुरुषोत्तमः। विनियोजयः सत्यसन्धो दाशार्हा स्वात्ततां पतिः। जीवो विनियता साक्षी मुकुन्दोमितविक्रमः। अम्भो निधिर्नन्दात्मा महोदधिशयोऽन्तकः। अजो महार्हः स्वभावो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्यः कृतज्ञो मेदनीपतिः। त्रिपत्स्त्रिदशाध्यक्षो महाशृङ्गः कृतान्कृत। महावराहो गोविन्दः सुषेणा कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः। वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुन्दवाखण्डपरशुर्दारुणो दर्मिणप्रदः। दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः। त्रिशामा शामगः श्यामा निर्वाणम् भेषजम् भिषग। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलीशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा सञ्क्षेप्ता क्षेमकृच्छिवः। श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः। स्वच्छः सङ्गः सतानन्दो नन्दिज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशयः। उदीढः सर्वतश्चक्षुरनीशः शाश्वस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानचितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः। कालनेमिनिहा वीरः शौरिः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देश्यवपो विष्णोर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाकर्मो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्वा महायज्ञो महाहविः। स्तवः स्तवप्रियः स्तोत्रम् स्तुति स्तोत्रारणप्रियः। पूर्णः पुरीता पुण्यः पुण्यकीर्तिर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमना हविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायणः। सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयो नलः। दृपः द्रुपदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीपमूर्तिर्मूर्तिमान्। अनेकमूर्तिर्व्यक्तः सत्मूर्तिः सताननः। एको नैकः स्वाकः किं यत्तत्पद अनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वाराङ्गश्चन्दकाङ्गदी। वीरः विषमः शून्यो धृताशीलचलश्चलः। अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो धुतिधरः सर्वशस्त्रभृतां वरः। प्रग्रहो निग्रहो व्यङ्गो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिर्चतुर्बाहु चतुर्व्यूह चतुर्गतिः। चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात्। समावर्तो निवर्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकशारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभो सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाह्रदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधोदुम्बरो शथश्चाणूरान्ध्रनिषूदनः। सहस्रार्ची सप्तजिह्वः सप्तेधा सप्तवाहनः। अमूर्तिनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्क्रशः स्थूला गुणभिन्नो गुणो महान्। अध्रता स्वध्रतः श्वास्या प्रागवंशो वंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः। आश्रमाश्रमणच्छामा सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयितादमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मापरायणः। अभिप्रायः प्रियार्हुर्ह प्रियकृत्प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्भुग्विभुः। रविर्विलोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्वीणा सदामर्षि लोकाधिष्ठानमद्भुतः। सनात सनातनतमः कपिलः कपिरप्ययः। स्वस्तिधा स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरोद्रः कुण्डली चक्री विक्रमुर्जितशासनः। सप्तादिगा सप्तशः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणा छम्मिडाम्बरः। विद्वत्तमो भीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुष्परनाशनः। वीरः रक्षणः सन्तो जीवनः परिव्यस्थितः। अनन्तरूपो अनन्तः सृजित्मन्युर्भयापः। चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जन्मादिर्भीमो भीमपराक्रमः। आधार निलयो धाता पुष्पहास प्रजागरः। ऊर्ध्ववर्गस्तब्धाचारः प्राणदः प्रणवाप्रणः। प्रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवनः। तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवः स्वस्तरुस्तारः सविता प्रतिपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभुग् यज्ञसाधनः। यज्ञान्तकृत् यज्ञगुह्य मन्नमन्नाद एव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। देवकी नन्दना स्रष्टा क्षितिशा पापनाशनः। शङ्खभृन्नन्दनी चक्रे साङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुध ॐ नम इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण परकीर्तितम्। य इदं शृणुया नित्यं यश्चापि परकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तको ब्राह्मणः क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्याच्छूद्रः सुखमाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात्। कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमान् ह्यः सदोत्थाय शुचिस्तगतमानसः। सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोति उत्तमम्। न भयं क्वचिदाप्नोति वीरं तेजश्च विन्दति। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगाद् वृद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमः। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मृत्यु वासुदेव परायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानां शुभं विद्यते क्वचित्। जन्म मृत्यु जरा व्याधि भयं नैवोपजायते। इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः। युज्येतात्मसुखं शान्ति श्रीधिस्मृतिकीर्तिभिः। न क्रोधो न च मार्तस्य न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौः सचन्द्रार्कनक्षत्रा खं दिशो भूर्महोदधिः। वासुदेवस्य वीर्येण वृधतानि महात्मनः। ससुरासुरगन्धर्वं सयक्षोग्रराक्षसम्। जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकान्युः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमं परिकल्प्यते। आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमाजङ्गमम् चेदम् जगन्नारायणोद्भवम्। योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च। वेदाः शास्त्राणि विज्ञानमेतत् सर्वम् जनार्दनात्। एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकशः। त्रिंलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः। इमम् सत्त्वम् भगवतो विष्णोर्व्यासेन कीर्तितम्। पठेद्य इच्छेत् पुरुषाः श्रेयः प्राप्तुम् सुखानि च। विश्वेश्वरमजम् देवम् जगतः प्रभवाप्ययम्। भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम्। ॐ तत्सदिति श्रीमहाभारते सत्साहितायाम् संहितायाम् वैयासिक्यमानुशासनिके प्रवर्णी भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिविसहस्रनामस्तोत्रम्।